संकष्टहरणं गणेशाष्टकम्। ॐ अस्य श्री संकष्टहरण स्तोत्रमन्त्रस्य श्री महागणपतिर्देवता संकष्टहरणार्थे जपे विनियोगः। ॐ काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैः ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलित रिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निसेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमद मिल्ललोल्लमतमलीमालं हिडिं हिडिं हिडिङ्कारपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेडम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपत मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं षोडपकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युडसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमो अन्त्यष्ट ठ ठ ठ सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमाधारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गसखट्कं खडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दशदिशि विदिता वाध्वाजाल्यः कपालं चस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यैर्मोदकानां स्तुतियुतविलसद् गीतवादित्रनादैः राजनस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्र्यः पवित्राणन भुवि विजयी द्यूतवादेऽपि वीरो यस्येष्यो विघ्नराजो निवसति हृदये भक्तिभाग यस्य रुद्रः इति श्री संकष्टहरणं गणेशाष्टकं सम्पूर्णम्।